चरकसंहिता निदानस्थानं प्रथमोऽध्यायः ज्वरनिदानम्। अथातो ज्वरनिदानं व्याख्यास्यामः इति स्माह भगवानात्रेयः। इह खलु हेतुर्निमित्तमायतनं कर्ता कारणं प्रत्ययः समुत्थानं निदानमिति अनर्थान्तरम्। तत्त्रिविधम्: असात्म्येन्द्रियार्थसंयोगः, प्रज्ञापराधः, परिणामश्चेति। अतस्त्रिविधा व्याधयः प्रादुर्भवन्ति: आग्नेयाः, सौम्याः, वायव्याश्च, द्विविधाश्चापरे राजसाः, तामसाश्च। तत्र व्याधिरामयो गद आतङ्को यक्ष्माज्वरो विकारो रोग इति अनर्थान्तरम्। तस्य उपलब्धिर्निदानपूर्वरूपलिङ्गोपशयसम्प्राप्तितः। तत्र निदानं कारणमिति उक्तमग्रे। पूर्वरूपं प्रागुत्पत्तिलक्षणं व्याधेः, प्रादुर्भूतलक्षणं पुनर्लिङ्गम्। तत्र लिङ्गमाकृतिर्लक्षणं, चिह्नं, संस्थानं, व्यञ्जनं, रूपमिति अनर्थान्तरम्। उपशयः पुनर्हेतुव्याधिविपरीतानां विपरीतार्थकारिणाय चौषधाहारविहाराणाम् उपयोगः, सुखानुबन्धः। सम्प्राप्तिर्जातिरागतिरिति अनर्थान्तरं व्याधेः। सा संख्या प्राधान्य विधि विकल्प बलकाल विशेषैर्भिद्यते। संख्या तावद् यथा अष्टौ ज्वराः, पञ्च गुल्माः, सप्त कुष्ठानि एवमादिः। प्राधान्यं पुनर्दोषाणां तरतमाभ्याम् उपलभ्यते। तत्र द्वयोस्तरः त्रिषु तम इति। विधिर्नाम द्विविधा व्याधयो निजागन्तुभेदेन, त्रिविधास्त्रिदोषभेदेन, चतुर्विधाः साध्यासाध्यमृदुदारुणभेदेन। समवेतानां पुनर्दोषाणाम् अंशांशबलविकल्पो विकल्पो अस्मिन्नर्थे। बलकालविशेषः पुनर्व्याधीनां ऋत्वहोरात्र आहारकालविधिविनियतो भवति। तस्माद् व्याधीन् भिषगनुपहत सत्त्वबुद्धिर्हेत्वादिभिर्भावैर्यथावदनुबुध्येत इति अर्थसंग्रहो निदानस्थानस्य उद्दिष्टो भवति। तं विस्तरेण उपदिशन्तो भूयस्तरमतोऽनुव्याख्यास्यामः। तत्र प्रथमत एव तावदाद्यान् लोभाभिद्रोहकोपप्रभावानष्टौ व्याधीन् निदानपूर्वेण क्रमेण व्याख्यास्यामः। तथा सूत्रसंग्रहमात्रै चिकित्सायाः चिकित्सितेषु चोत्तरकालै यथोपचितविकारान् अनुव्याख्यास्यामः। इह खलु ज्वर एवादौ विकाराणामुपदिश्यते तत्प्रथमत्वाच्छारीराणाम्। अथ खलु अष्टाभ्यः कारणेभ्यो ज्वरः संजायते मनुष्याणां तद्यथा वातात्, पित्तात्, कफात्, वातपित्ताभ्यां, वातकफाभ्यां, पित्तकफाभ्यां, वातपित्तकफेभ्यः आगन्तोरष्टमात् कारणात्। तस्य निदानपूर्वरूपलिङ्ग उपशय विशेषान् अनुव्याख्यास्यामः। रूक्षलघु शीत वमन विरेचन आस्थापन शिरोविरेचनातियोग व्यायाम वेगसन्धारणानशनाभिघात व्यवायोद्वेग शोक शोणितातिशेक जागरण विषम शरीर न्यासेभ्योऽतिसेवितेभ्यो वायुः प्रकोपमापद्यते। स यदा प्रकुपितः प्रविश्यामाशयमूष्मणा सह मिश्रीभूयाद्यमाहारपरिणामधातुं रसनामानमन्ववेत्य रसस्वेदवहानि स्रोतांसि पिधायाग्निमुपहत्य
पक्तिस्थानादूष्माणं बहिर्निरस्य केवलं शरीरमनुप्रपद्यते तदा ज्वरमभिनिर्वर्तयति। तस्येमानि लिङ्गानि भवन्ति तद्यथा विषमारम्भविसर्गित्वम् ऊष्मणो वैषम्यं तीव्रतनुभावानवस्थानानि ज्वरस्य जरणान्ते दिवसान्ते निशान्ते घर्मान्ते वा ज्वरस्याभ्यागमनमभिवृद्धिर्वा विशेषेण परुषारुणवर्णत्वं नखनयनवदनमूत्रपुरीषत्वचामत्यर्थं तृप्तिभावश्च अनेकविधोपमाश्चलाश्चलाश्च वेदनास्तेषां तद्यथा पादयोः सुप्तता पिण्डिकयोरुद्वेष्टनं जानुनोः केवलानां च सन्धीनां विश्लेषणम् ऊर्वोः सादः कटिपार्श्वपृष्ठस्कन्ध बाह्वंसोरसायि च भग्नरुग्णमृदितमथितचटितावपाटितावनुन्नत्वमिव हन्वोश्चाप्रसिद्धिः स्वनश्च कर्णयोः शङ्खयोर्निस्तोदः कषायास्यता आस्यवैरस्यं वा मुखतालुकण्ठशोषः पिपासा हृदयग्रहः शुष्कच्छर्दिः शुष्ककासः क्षवथूद्गारविनिग्रहः अन्नरसखेदः प्रसेकारोचकाविपाकाः विषादजृम्भा विनाम वेपथु श्रमभ्रमप्रलापप्रजागर रोमहर्षदन्तहर्षाः उष्णाभिप्रायता निदानोक्तानामनुपशयो विपरीतोपशयश्चेति वातज्वरस्य लिङ्गानि भवन्ति। उष्णाम्ललवणक्षारकटुकाजीर्णभोजनेभ्यो अतिसेवितेभ्यस्तथा तीक्ष्णातपाग्निसन्तापश्रमक्रोधविषमाहारेभ्यश्च पित्तं प्रकोपमापद्यते। तद्यदा प्रकुपितमामाशयादूष्माणमुपसृज्य आद्यमाहारपरिणामधातुं रसनामानमन्ववेत्य रसस्वेदवहानि स्रोतांसि पिधाय द्रवत्वादग्निमुपहत्य पक्तिस्थानादूष्माणं बहिर्निरस्य प्रपीडयत् केवलं शरीरमनुप्रपद्यते तदा ज्वरमभिनिर्वर्तयति। तस्येमानि लिङ्गानि भवन्ति तद्यथा युगपदेव केवले शरीरे ज्वरस्याभ्यागमनमभिवृद्धिर्वा भुक्तस्य विदाहकाले मध्यन्दिनेऽर्धरात्रे शरदि वा विशेषेण कटुकास्यता घ्राणमुखकण्ठौष्ठतालुपाकः तृष्णा मदो भ्रमो मूर्च्छा पित्तच्छर्दनम् अतिसारः अन्नद्वेषः सदनं खेदः प्रलापः रक्तकोठाभिनिर्वृत्तिः शरीरे हरितहारिद्रत्वन्नखनयनवदनमूत्रपुरीषत्वचाम् अत्यर्थमूष्मणस्तीव्रभावः अतिमात्रं दाहः शीताभिप्रायता निदानोक्तानुपशयो विपरीतोपशयश्चेति पित्तज्वरलिङ्गानि भवन्ति। स्निग्धगुरुमधुरपिच्छिलशीताम्ललवणदिवास्वप्न हर्षाव्यायामेभ्योऽतिसेवितेभ्यः श्लेष्मा प्रकोपमापद्यते। स यदा प्रकुपितः प्रविश्यामाशयमूष्मणा सह मिश्रीभूयाद्यमाहारपरिणामधातुं रसनामानमन्ववेत्य रसस्वेदवहानि स्रोतांसि पिधायाग्निमुपहत्य पक्तिस्थानादूष्माणं बहिर्निरस्य प्रपीडयन् केवलं शरीरमनुप्रपद्यते तदा ज्वरमभिनिर्वर्तयति। तस्येमानि लिङ्गानि भवन्ति तद्यथा युगपदेव केवले शरीरे ज्वरस्याभ्यागमनमभिवृद्धिर्वा भुक्तमात्रे पूर्वाह्णे पूर्वरात्रे वसन्तकाले वा विशेषेण
गुरुगात्रत्वम् अनन्नाभिलाषः श्लेष्मप्रसेकः मुखमाधुर्यं हृल्लासः हृदयोपलेपः स्तिमितत्वं छर्दिः मृद्वग्निता निद्राधिक्यं स्तम्भः तन्द्रा कासः श्वासः प्रतिश्यायः शैत्यं श्वैत्यं च नखनयनवदनमूत्रपुरीषत्वचाम् अत्यर्थं च शीतपीडका भृशमङ्गेभ्य उत्तिष्ठन्ति उष्णाभिप्रायता निदानोक्तानुपशयो विपरीतोपशयश्च इति श्लेष्मज्वरलिङ्गानि भवन्ति। विषमाशनादनशनादन्नपरिवर्ताद् ऋतुव्यापत्तेरसात्म्यगन्धोपघ्राणाद् विषोपहतस्य च उदकस्योपयोगाद् गरेभ्यो गिरीणाय चोपश्लेषात् स्नेहस्वेदवमन विरेचन आस्थापन अनुवासन शिरोविरेचनानामयथावत् प्रयोगात् मिथ्यासंसर्जनाद्वा स्त्रीणाय च विषमप्रजननात् प्रजातानाय च मिथ्योपचाराद् यथोक्तानाय च हेतूनां मिश्रीभावाद् यथा निदानं द्वन्द्वानामन्यतमः सर्वे वा त्रयो दोषा युगपत् प्रकोपमापद्यन्ते ते प्रकुपितास्तयैवानुपूर्व्या ज्वरमभिनिर्वर्तयन्ति। तत्र तथोक्तानाय ज्वरलिङ्गानां मिश्रीभावविशेषदर्शनाद्द्वान्द्विकमन्यतमै ज्वरं सान्निपातिकं वा विद्यात्। अभिघाताभिषङ्गाभिचाराभिशापेभ्य आगन्तुर्हि व्यथापूर्वोष्टमो ज्वरो भवति। स किञ्चित्कालमागन्तुः केवलो भूत्वा पश्चाद्दोषैरनुबध्यते। तत्राभिघातजो वायुना दुष्टशोणिताधिष्ठानेन अभिषङ्गजः पुनर्वातपित्ताभ्याम् अभिचाराभिशापजौ तु सन्निपातेन अनुबध्येते। स सप्तविधाज्वराद्विशिष्टलिङ्गोपक्रम समुत्थानत्वाद्विशिष्टो वेदितव्यः कर्मणा साधारणेन चोपचर्यते इति अष्टविधा ज्वरप्रकृतिरुक्ता। ज्वरस्त्वेक एव सन्तापलक्षणः तमेवाभिप्रायविशेषाद्विविधमाचक्षते निजागन्तुविशेषाच्च। तत्र निजं द्विविधं त्रिविधं चतुर्विधं सप्तविधं चाहुर्भिषजो वातादिविकल्पात्। तस्येमानि पूर्वरूपाणि भवन्ति तद्यथा मुखवैरस्यं गुरुगात्रत्वम् अनन्नाभिलाषः चक्षुषोराकुलत्वम् अश्रुवागमनं निद्राधिक्यम् अरतिः जृम्भा विनामः वेपथुः श्रमभ्रमप्रलापजागरणरोमहर्षदन्तहर्षाः शब्दशीतवातातपसहत्वासहत्वम् अरोचकाविपाकौ दौर्बल्यम् अंगमर्दः सदनम् अल्पप्राणता दीर्घसूत्रता आलस्यम् उचितस्य कर्मणो हानिः प्रतीपता स्वकार्येषु गुरूणां वाक्येष्वभ्यसूया बालेभ्यः प्रद्वेषः स्वधर्मेष्वचिन्ता माल्यानुलेपनभोजनपरिक्लेशनं मधुरेभ्यश्च भक्ष्येभ्यः प्रद्वेषः अम्ललवणकटुकप्रियता च इति ज्वरस्य पूर्वरूपाणि भवन्ति प्राक्सन्तापात् अपि चैनं सन्तापार्थमनुबध्नन्ति इति एतानि एकैकशो ज्वरलिङ्गानि व्याख्यातानि भवन्ति विस्तरसमासाभ्याम्। ज्वरस्तु खलु महेश्वरकोपप्रभवः सर्वप्राणभृतां प्राणहरो देहेन्द्रियमनस्तापकरः प्रज्ञाबलवर्णहर्षोत्साहह्रासकरः श्रमक्लममोहाहारोपरोधसंजननः ज्वरयति शरीराणीति ज्वरः। नान्ये व्याधयस्तथा दारुणा बहूपद्रवा दुश्चिकित्स्याश्च यथायम्। स सर्वरोगाधिपतिः
नानातिर्यग्योनिषु च बहुविधैः शब्दैरभिधीयते। सर्वे प्राणभृतः सज्वरा एव जायन्ते, सज्वरा एव म्रियन्ते च। स महामोहः तेनाभिभूताः प्राग्दैहिकं देहिनः कर्म किञ्चिदपि न स्मरन्ति। सर्वप्राणभृताय च ज्वर एवान्ते प्राणानादत्ते। तत्र पूर्वरूपदर्शने ज्वरादौ वा हितं लघ्वशनमपतर्पणं वा ज्वरस्यामाशयसमुत्थत्वात् ततः कषायपानाभ्यङ्गस्नेहस्वेद प्रदेहपरिषेकानुलेपन वमनविरेचनास्थापनानुवासनोपशमन नस्तः कर्म धूपधूमपानायजन क्षीरभोजनविधानै च यथा स्वयं युक्त्या प्रयोज्यम्। जीर्णज्वरेषु तु सर्वेष्वेव सर्पिषः पानं प्रशस्यते यथा स्वौषधसिद्धस्य। सर्पिर्हि स्नेहाद् वातं शमयति, संस्कारात् कफं, शैत्यात् पित्तमूष्माणै च। तस्मात् जीर्णज्वरेषु सर्वेष्वेव सर्पिर्हितमुदकमिवाग्निप्लुष्टेषु द्रव्येष्विति। भवन्ति चात्र यथा प्रज्वलितं वेश्म परिषीचति वारिणा, नराः शान्तिमभिप्रेत्य तथा जीर्णज्वरे घृतम्। स्नेहाद्वातं शमयति, शैत्यात् पित्तं नियच्छति, घृतं तुल्यगुणं दोषं, संस्कारात्तु जयेत् कफम्। नान्यः स्नेहस्तथा कश्चित् संस्कारमनुवर्तते, यथा सर्पिरतः सर्पिः सर्वस्नेहोत्तमं मतम्। गद्योक्तो यः पुनः श्लोकैरर्थः समनुगीयते, तद्व्यक्तिव्यवसायार्थं द्विरुक्तं तन्न गर्ह्यते। तत्र श्लोकाः त्रिविधं नामपर्यायैर्हेतुं पञ्चविधं गदं, गदलक्षणपर्यायान् व्याधेः पञ्चविधं ग्रहम्। ज्वरमष्टविधं तस्य प्रकृष्टासन्नकारणं, पूर्वरूपै च रूपै च भेषजं संग्रहेण च। व्याजहार ज्वरस्याग्रे निदाने विगतज्वरः, भगवानग्निवेशाय प्रणताय पुनर्वसुः। इत्यग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते निदानस्थाने ज्वरनिदानं नाम प्रथमोऽध्यायः।